अथ सर्पसूक्तम्। श्रीगुरुभ्यो नमः। हरिः ओम्। स्वप्नस्वप्नाधिकरणे सर्वन्निष्वापयाजिनम् आत्सूर्यमन्यात् स्वापयद्दिव्यो ओषञ्जाग्रजादहम् अजगरो नाम सर्पः सर्पिरविशो महान् तस्मिन् हि सर्पस्तुधितस्तेन त्वा स्वापयामसे सर्पः सर्पो अजगरः सर्पिरविशो महान् तस्य सर्पात् सिन्धवस्तस्य गाथमशेमहे कालिको नाम सर्पो नवनागसहस्रबलः यमुनः हृदयहसो जातो ओजो नारायणवाहनः यदि कालिकदो तस्य यदि कालिकाद्भजात् जन्मभूमिमतिक्रान्तो निर्विशो जाति कालिकः आजाहीन्द्रपथिभिरीलितेभिर्यज्ञमिमन्नो भागधेयं जुषस्व तृप्ताञ्जहुर्मातुलस्य वयोषा भागस्ते पैतृष्वसे एवपामिव यशस्करं बलवन्तं प्रभुत्वन्तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिर्नराणां सुमङ्गल्यं सततं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविष उच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्प नमोऽस्तु ते ये दोरोचने दिवो देवासूर्यस्य रश्मिषु येषामप्सु सदस्कृतन्तेभ्यः सर्पेभ्यो नमः या इषवो जातुधानानां ये वा वनस्पतिगुंरणो एवापटेषु शेरते तेभ्यः सर्पेभ्यो नमः भुजङ्गाय विद्महे चक्षुश्रवणाय धीमहि तन्नः सर्पः प्रचोदयात् वासुकी तक्षकश्चैव ऐरावत धनञ्जयो कर्कोटकः शङ्खपालो अनन्तः शेषदेवता इति सर्पसूक्तम्। हरिः ओम्।